नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। विद्यालय अवकाशस्य मिथ्या प्रचारः। ओडिशा सर्वकारस्य सूचना जनसंपर्क विभागस्य पत्रशिरसि विद्यालयस्य अवकाशस्य घोषणायाः विषये एका वार्ता सामाजिक गणमाध्यमेषु प्रचलनं भवति। ओडिशा आरक्षी तत् मिथ्या इति वर्णितवान् अस्ति, तथा च एषः दण्डनीयः अपराधः अस्ति इति उक्तवान्। विद्यालयेषु 15 दिवसान् यावत् द्वारमुन्मुक्तं न भवति। कोरापुट जिल्लायाः पतंगीखण्डे व्यथित शिक्षा व्यवस्था। बारागोलुरस्य पञ्चायतस्य पञ्चविद्यालय सहित सर्वे प्राथमिक विद्यालयाः 15 दिवसात् अधिकं यावत् उन्मुक्तं न भवति इति ग्रामजनाः आक्रोशितवन्तः। राज्य सर्वकारेण पञ्चायत सदरस्य पञ्च उच्च विद्यालयाः ग्रामजनानां हिताय परिवर्तिताः। लोकसेवा परीक्षायाः शीर्षस्थाने आदित्य श्रीवास्तवः। संघ लोकसेवा आयोगेन लोकसेवा परीक्षा 23+200 अंकपत्रं प्रकाशितम्। यूपीएससी परीक्षायां निर्वाचिता अभ्यर्थिनः अधिकारिकजालस्थले गत्वा स्वयं अंकं द्रष्टुं शक्नुवन्ति। इदानीं समग्र भारते आदित्य श्रीवास्तवः यूपीएससी परीक्षायां शीर्षस्थानम् अधिकृतवान्। कलरापत्र व्याघ्रः महिषं हत्वा खादितवान्। नुआपड़ा जिल्लायां पुनः व्याघ्र आतंकः। नुआपड़ा मण्डलस्य धर्मबन्धा श्रेण्यां स्थितस्य सियारी बोहरा ग्रामस्य गोकुलविहारस्य वृषभं कलरापत्रीय व्याघ्रेण मारयित्वा खादितम्। नुआपड़ा वनविभागः स्थलं प्राप्य अन्वेषणं प्रारभत। एतादृशी घटना शनिवासरे प्रातः काले नुआपड़ा मण्डलस्य धर्मबन्ध परिधिस्थे सियारी बोहरा ग्रामे अभवत्। ह्यः राज्ये 45 डिग्री तापमानं भवति स्म। ग्रीष्मस्य प्रकोपः समग्र राज्ये सर्वत्र दृश्यते इति प्रतिवेदनम् अस्ति। यथा यथा राज्ये उष्मग्रीष्मकालः प्रचलति तथा ह्यः तापमानं 45 डिग्री अतिक्रान्तम् अस्ति। भुवनेश्वर क्षेत्रीय मौसम केन्द्रस्य अनुसारं राज्यस्य 13 नगरेषु 43 डिग्रीतः अधिकं तापमानं, 30 नगरेषु 40 डिग्रीतः अधिकं तापमानं ज्ञातम्। नौसेना प्रमुखत्वेन नियुक्तः वाइस एडमिरल दिनेश त्रिपाठी। वाइस एडमिरल दिनेश त्रिपाठी भारतीय नौसेनायाः नूतन प्रमुखत्वेन नियुक्तः। गुरुवासरे रात्रौ विलम्बेन केन्द्र सर्वकारेण एषा घोषणा कृता। दिनेश त्रिपाठी अधुना नौसेना प्रमुखः एडमिरल आर हरिकुमारस्य स्थाने भविष्यति। यदि हरिकुमारः 30 दिनाङ्के निवृत्तः भवति तर्हि दिनेश त्रिपाठी तस्मिन् दिने कार्यभारं स्वीकरिष्यति। निर्माणाधीनं 4 तलविशिष्टं भवनं पतितम्। दिल्ली नगरे निर्माणाधीनं 4 तलविशिष्टं भवनं पतितम् अस्ति। सायं 3:30 भवनं सहसा भूमौ पतितम्, परन्तु अस्मिन् प्रसंगे कस्यचित् हानिः न अभवत्। निर्माणकार्यस्य आरम्भात् एव एतत् निर्माणाधीनं भवनम् अवनतम् आरब्धम् इति जनाः वदन्ति। 5 वर्षेषु देशस्य कृते 5 निमेषान् बहिः निष्कासयन्तु। भारते भवितुं शक्नुवन्तः लोकसभा निर्वाचनस्य प्रथमचरणस्य मतदानं पूर्वमेव सम्पन्नम् अस्ति। अधुना द्वितीयचरणस्य मतदानं एप्रिल मासस्य 26 दिनाङ्के भविष्यति, परन्तु निर्वाचन आयोगः मतदानस्य प्रतिशतं वर्धयितुं प्रयत्नाः निरन्तरं कुर्वन् अस्ति। अस्मिन् समये सर्वोच्च न्यायालयस्य मुख्य न्यायाधीशः DY चन्द्रचूडः देशस्य नागरिकेभ्यः सामान्य निर्वाचने मतदानं कर्तुम् आह्वानं कृतवान् इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।